रामेथ गोकुलगते प्रमदा प्रसक्ते हूतानुपेतयमुना दमने मदान्धे स्वैरं समारमतिसेवकवादमूढो दूतं न युङ्क्त तव पौण्ड्रकवासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायाम् दूतेऽथ यातवति यादवसैनिकैस्त्वं यातो ददर्शितवपुः किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्कमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलम् कालायसं निजसुदर्शनमस्य तोऽस्य कारानलोत्करकिरेण सुदर्शनेन शीर्षं चकर्थितममर्धित चास्य सेनां तन्मित्रकाशिपशिरोऽपि चकर्थ काश्याम् जाल्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुज्यमेव भवदैक्यध्यागतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोऽथ सुदक्षिणाख्यः सर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाण्ड्ररणातिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्ति कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमासि विसर्जितकालचक्रम् अभ्यापतत्यमितधाम्नि भवन्महास्त्रे हाहेति विद्युतवते खलु घोरकृत्या रोषात्सु दक्षिणमदक्षिणचेष्टितं त्वं पुप्लोष्टचक्रमपि काशीपुरीमधाक्षीत् स खलु विविधो रक्षो घाते कृतोऽपकृतिपुरा तव तु कलया मृत्युं प्राप्तं तदा खलतां गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हरिणा युध्यन्नद्धापपादतराहतः साम्बं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरूणाम् यातस्तद्वाक्यरोषो धृतिकरिनगरो मोचयामास रामः ते घात्या पाण्डवेयैरिचेदुपृतूनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्तै निसेवे।